मुच्यन्ते सर्वकिल्बिषैः भवन्ति भूतानि पर्जन्यासन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्मा समद्भवः कर्मद्ब्रह्मोत्परमं विद्धि ब्रह्माक्षरसमद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् अगायुरिन्द्रियारामो मोघं पार्थ सजीवति इन्द्रियो रामामोघं पार्थ सजीवति यस्मात् परतिरेवस्यदात्मतृप्तच्च मानवः अन्येव च सन्तुष्टः तस्य कार्याणि विद्यते दैवतस्य कृतेनार्धो न कृतेनेह गच्छन सर्वभूतेषु कच्चिद्धर्तन्यपाश्रय तस्मादसत्तदं कार्यं कर्म समाचर असक्तो गजरं कर्म धनमाप्नोति पूरुषः कर्म नैव हि संसिद्धिमासिता जनकादयः लोकसङ्ग्राममेवापि सम्पश्यन् कर्तुमर्हसि यदा चरति श्रेष्ठ तत्तदेवेतरो जनः प्रमाणं कुरुते लोकधनुवर्तते न मे पार्थासि कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि विवाहं न वर्तेयं साधु कर्मण्यतन्द्रितः वर्तानुवर्तन्ते मनुष्या पार्थ सर्वशः मे लोकान् कुर्यां कर्म चेतसा संगतस्य च कर्ता च साम्याहुहन्यमाने सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत विद्वान् सक्ता स्वीकिर्लोचन संग्रहम् न बुद्धिभेदं जरयेद ज्ञानं कर्म संज्ञानाम् दोषमिच्छेव कर्माणि विद्यान् युक्त समाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहंकार विमूढात्मा कर्ता मतिमन्यते तत्त्वमुक्तो महाभावो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न संयते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदोन्मन्दा कृष्णभिन्ना विचालये मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा निर्ममो भूत्वा इतस्य विगतधरा एते मदमिदं नित्यमनुतिष्ठन्ति मानवः अनन्तो श्रूयन्तो मुच्यते तेऽपि कर्मभिः ये त्वदभ्यसूयन्तो नानुतिष्ठन्ति मे मदम् सर्वज्ञानविमोढान्तानि विद्यानसानचेतसा श्रेष्ठशेषस्य प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहाकिरिकरिष्यति इन्द्रियासेन्द्रियस्यार्थे रागद्वेषव्यवस्थितौ पूर्णवशमाग्रेचौ तौ हंस्य परिपरिणो सधर्मो विगुणः परधर्मा स्वनुष्ठितः धर्मे निधनं श्रेय परधर्मोपयापः अर्जुन उवाच केन प्रयोक्तयं पापं चरति पूरिषा अनिच्छन्नपि वार्ष्णेयबलादिवनियोजितः भगवान् उवाच कामयेष क्रोधयेष रजो गुणसमुद्भवः ध्रुवेनाव्रियते वैर्निर्यदादर्शो मलेन च आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा इंद्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते अस्मात्त्वमिन्द्रियाण्यादौ नियम्य परदर्शवः इंद्रियाणि परन्याहुरिन्द्रियेभ्य परं मनः एवं बुद्धेः परं बुद्ध्वा संस्थाप्यात्मनमात्मनः ओम दशरथ श्रीमद्भगवद्गीतासु उपनिषत्सु तृतीयोऽध्यायः। ओम श्री कृष्ण परब्रह्मणे नमः। మనం ఈ కార్యక్రమం ఇక్కడ ఏర్పాటు చేసుకోవడానికి పూజ్యశ్రీ పరమేశ్వరయ్య గారి విగ్రహ ప్రతిష్ఠ సందర్భంగా ఏర్పాటు చేసుకున్నాం. ఇంకొక 10 నిమిషాలు ప్రతిష్ఠ కార్యక్రమానికి టైం ఉంది కాబట్టి